सर्वेभ्यः नमो नमः। शरीरमाद्यं खलु धर्मसाधनम्। अस्माभिः शरीरस्य विषये चिन्तितम्। अधुना शरीररक्षणं, शरीरस्वास्थ्यं, तत् शरीरस्वास्थ्यं कथं रक्षणीयम्, अर्थात् शरीरस्वास्थ्यरक्षायाः ये उपायास्सन्ति तेषां विषये यदि अस्माभिः चिन्त्यते चेत् तदा त्रयोपस्तम्भाः शरीररक्षायाः कृते, ते के? तर्हि त्रयोपस्तम्भाः आहारनिद्राब्रह्मचर्यम्। स्वाभाविकतया एतस्य सूत्रस्य अर्थः आहारनिद्राब्रह्मचर्यात्मकेन त्रिविधाधारेण एव इदं वपुः सुदृढतया सुस्वास्थ्यपरिपूर्णं वयं धारयितुं शक्नुमः। तत्र आदौ आहारः चिन्तनीयः। आहारः तदर्थं चिन्तनीयः यतोहि अन्नं वै प्राणाः, अन्नेन एव आधारितम् एतत् सर्वमस्ति। अन्नं तत् प्राणरूपमस्ति। एतत् अन्नं शारीरिकसुस्वास्थ्यम् इच्छता जनेन कीदृशम् अन्नं भक्षणीयम् इति चिन्तायां हितभोग्, मितभोग्, ऋतभोग् इति वयं जानीमः। अरे, आहारस्य चिन्ता तु भगवता कृष्णेन युद्धावसरे, तत्र प्रश्नः आसीत् अर्जुनस्य, एतान् नहन्तुमिच्छामि ज्ञतोऽपि मधुसूदन, किन्तु युक्त्या प्रयुक्त्या समाजबोधाय समाजस्य स्वास्थ्यं सुदृढं भवेत्, मानवः सुदृढः चेत् तदा स्वाभाविकतया परमात्मानं प्रति उत वा परमात्मानं ध्यातुं समर्थः भवति। अत एव तु परमात्मना श्रीकृष्णेन भगवद्गीतायां षष्ठे अध्याये सप्तदशतमे श्लोके कथितं, युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसो युक्तस्वप्नावबोधस्य योगो भवति दुःखः, योगो भवति दुःखः। आहारशुद्धिः एव परमार्थस्य मोक्षस्य प्रापणावसरे सम्पूर्णतया सहायतां करोति। अत एव तु उपनिषद्यपि आहारशुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः, स्मृतिलब्धे सर्वग्रन्थीनां विप्रमोक्षः इति छान्दोग्योपनिषदि। अतः आहारस्य चिन्ता तु सदा सर्वथा अस्माभिः कर्तव्या एव। यादृशं भक्षेदन्नं बुद्धिर्भवति तादृशी, अतः पवित्रं सदा सर्वदा भगवदर्पितं प्रसादरूपं तथा च अन्नं वै प्राणाः, अन्नं भगवत्स्वरूपम्। अन्नं ब्रह्मा, अर्षो विष्णुः, भोक्ता देवो महेश्वरः, एवं ज्ञात्वा नरो भुङ्क्ते सोन्नदोषैः अलिप्यते, तादृशः भावः परिसेवनीयः। भोजनविषये नियमानाम् अङ्गीकारस्तु कर्तव्यः एव। मिताः स्युः
సాత్వికాహారాః రాజసాః పూర్ణభోజనాః తామసాస్త్వధికాహారాః ఆహారాస్ త్రివిధాః స్మృతాః. సాత్వికో ఆహారః మితః, మితః ఇది ప్రమాణితః, అతః మర్యాదితః ఏవ ఆహారః. దేహరక్షార్థం పరమాత్మనా ఈశ్వర ప్రదత్త ప్రసాద ప్రదత్తం యదన్నం తత్ ప్రసాద రూపేణ ఔషధతుల్యం అస్మాభిః సర్వదా గ్రాహ్యం. అత్యాహారం అనాహారం నిత్యం యోగి వివర్జయ. అత్యాహారేణాపి న భవ్యం, మితాహారేణాపి న భవ్యం. అతః అస్మాభిః ఆహార విషయ సదా సర్వదా చింతనం విధేయం. హితాశి స్యాత్ మితాశి స్యాత్ కాలభోజీ జితేంద్రియః పశ్యన్ రోగాన్ బహూన్ కష్టాన్ బుద్ధిమాన్ విషమాశనాత్. విషమం అపి భోజనం అస్మాభిః న కరణీయం. ఏతత్ సర్వం చింతనీయమస్తి. యతో హి ఆహారః సప్రమాణికః, యతో హి ఆహారః ఋత్వనురూపః, యతో హి ఆహారః సదా సర్వదా హితకారకః. ఏతదర్థమేవ ఏతత్ సూత్రమస్తి. హితభుగ్ మితభుగ్ ఋతభుగ్ అనేన ప్రకారేణ స్వాస్థ్య రక్షణ విషయ శరీర స్వాస్థ్య రక్షణ విషయ సదా సర్వదా ప్రథమోపాయస్తు ఆహార విషయస్యవ చింత ఇతి